ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां मण्डनमिश्रमतः निरासः मूलानुरोधेन दृष्टः। इदानीं तत्रैव व्याख्यानं। प्रयोग अनापत्तिम् उपपादयति। संयोगाख्यस्येति। गमनजन्यसंयोगाश्रयो ग्रामः इति प्रयोगः न स्यात्। संयोगाख्यस्य फलस्य गमनरूपत्वेन तज्जन्यत्वाभावादिति मूले अस्ति। तत्र संयोगाख्यस्य इत्यादिना हेतुः उच्यते। गमनशब्दस्य भावल्युडन्ततया ल्युटश्च धात्वर्थ अनुवादमात्रफलकतया गमनशब्दः संयोगमात्रबोधकः। गमनशब्दस्य भावल्युट् परतया अत्र विवक्षा अस्ति। तथा सति ल्युटश्च धात्वर्थ अनुवादमात्रफलकतया ल्युट् धात्वर्थम् अनुवदति तावदेव। अतः गमनशब्दः संयोगमात्रबोधकः इति स्यात्। तत्र व्यापारादिकं तु न प्रविष्टमस्ति इति कृत्वा। तथा च संयोगजन्यसंयोगाश्रयः इत्यर्थकः सः प्रयोगः इति पर्यवसानेन बाधितः इति भावः। वस्तुतः व्यापारजन्यफलाश्रयः इति एवं विवक्षा अस्ति, परन्तु इदानीं संयोगजन्यफलाश्रयः इत्येवं तत्र आपत्तिः स्यादिति। अतः संयोगजन्यसंयोगाश्रयः इत्यर्थकः सः प्रयोगः इति पर्यवसानं स्यात्, तथा सति बाधितः सः प्रयोगः इत्येवम्। ततः तज्जन्यत्वाभावादिति। व्यापारस्य धात्वर्थत्वे तु अत्र विषयः समाप्तः। व्यापारस्य धात्वर्थत्वे तु चलनरूपधात्वर्थव्यापारजन्यत्वस्य संयोगे सत्त्वात् तत्प्रयोगोपपत्तिः स्पष्टैव इति भावः। यदि धात्वर्थः व्यापारः इति यदि स्वीक्रियते तर्हि तत्र चलनरूपः यः धात्वर्थः व्यापारः तज्जन्यत्वं संयोगस्य अस्ति इति कृत्वा गमनजन्यसंयोगाश्रयः इति तु युज्यते एव प्रयोगः। अतः भवद्रीत्या तु अयं प्रयोगः उपपादयितुं न शक्यते। भवन्मतानुसारेण अयं प्रयोगः उपपादयितुं न शक्यते इति। गमनाश्रयः ग्रामः इति गमनाश्रयः ग्रामः इति प्रयोग आपत्तिः अस्ति इत्येवम्। गमनपदार्थस्य संयोगरूपतया संयोगाश्रयः ग्रामः इतिवत् अबाधितार्थबोधकतया साधुत्वापत्तिः संयोगाश्रयः ग्रामः इति प्रयोगः इष्यते। तत्र फलाश्रयः ग्रामः इति। तथा धातोः कः अर्थः? संयोगः एव अर्थः। तथा सति गमनाश्रयः ग्रामः इत्येवं प्रयोगः तत्र आपद्येते इति। अतः साधुत्वापत्तिरिति भावः। एवं फलानुकूलव्यापारारम्भेऽपि फल अनुत्पत्तिदशायां पाको भवतीति प्रयोग अनापत्तिः। फल अनुकूलव्यापार आरम्भे एतावता फलं न निष्पन्नं, विक्लित्यादिकं न निष्पन्नं, विक्लित्यनुकूलव्यापारः आरब्धः अस्ति। पाकः आरब्धः नाम पाकः नाम क्रिया काचन आरब्धा अस्ति। तस्याम् अवस्थायां फलं नोत्पन्नमिति स्थितिः। अतः उक्तं फल अनुत्पत्तिदशायां पाको भवति इति व्यवहारः लोके दृश्यते। सः इदानीं न स्यात्। किमर्थं? तत्र धात्वर्थः संयोगः एव अस्ति। संयोगः भवति इति तत्र भवति नाम उत्पद्यते इति न, पाकः अस्ति इत्येवं प्रयोगोऽपि तत्र न स्यात्। अतः प्रयोग अनापत्तिः। व्यापार अपगमेऽपि तत्र व्यापारः सर्वांशे समाप्तः। ओदनः निष्पन्नः अस्ति फलवत्तादशायाम्। ओदनः निष्पन्नः तादृशविक्लित्तिरूपफलमस्ति इति कृत्वा पाको विद्यते इत्येवं प्रयोगः स्यात्। विक्लित्तिस्तु विद्यते इदानीमपि, अतः पाकः विद्यते इति प्रयोगः इदानीमपि स्यादित्येवं प्रयोगापत्तिश्च इति बोध्यम्। इत्येवं दोषाः तत्र कौस्तुभे उक्ताः। एते सर्वेपि दोषाः कौस्तुभे उक्ताः। तादृशदोषोऽपि अत्र स्यादित्येवं। व्यापारस्य फलवत् धातुवाच्यत्वाङ्गीकारे तु न कोऽपि दोषः। फलं यथा धातुना उच्यते इति भवता स्वीक्रियते, व्यापारः अपि विशेषतया धातुना बुध्यते इत्यदि स्वीक्रियते, अयं दोषो नास्ति। किमर्थम् अयं दोषो नास्ति इति चेत् फलानुकूलव्यापारः आरब्धः फलं न जातम् इत्यस्याम् अवस्थायां तत्र व्यापारः अस्ति इति कृत्वा पाको भवति। विशेष्यभूतः व्यापारः अस्ति, पाको भवति इति वक्तुं शक्यते व्यापारस्य सद्भावात्। यत्र व्यापारः सर्वांशे समाप्तः फलं तु अस्ति, तदवस्थायां तत्र किमुच्यते इदं विशेष्यभूतः व्यापारः तत्र न वर्तते इति कृत्वा पाको विद्यते इति प्रयोगः वारयितुं शक्यते।
अतः व्यापारस्य धातुवाच्यत्वे अयं दोषः सर्वोऽपि वार्यते, अन्यथा अनेके दोषाः अस्मिन् पक्षे भवन्ति इत्येवम्। तत्र पुनः शङ्का आसीत् ल्युटाभाववाचकेन इत्यादि तदत्र उच्यते। ल्युटेति आख्यातप्रत्ययस्यैव व्यापारार्थकत्वम् इति न ब्रूमः, किन्तु धातोत्तरप्रत्ययस्य व्यापारः कस्य इति चेत् प्रत्ययस्यैव व्यापारार्थकत्वं व्यापारः अर्थः इति न अस्माभिरुच्यते। अन्यस्य कस्यापि प्रत्ययस्य व्यापारः अर्थः इति नास्ति इति तु न, अन्येषामपि प्रत्ययानां व्यापारः अर्थः भवितुमर्हति। इदं कथं तत्र उच्यते इति चेत् उत्तरतः विद्यमानः यः प्रत्ययः तस्य व्यापारः इत्यर्थः इत्येवम्। आख्यातप्रत्ययस्यैव व्यापारार्थकत्वमिति नास्ति, धातोत्तरकाले यः प्रत्ययः वर्तते तस्य व्यापारार्थकत्वम् इत्येवं स्वीक्रियते। तेन पूर्वोक्तः दोषः सर्वोऽपि वारयितुं शक्यते। कथं? तेन कृत्प्रत्ययस्य ल्युट् भयादेरपि व्यापारार्थकत्वमिति भावः। धातोत्तरकाले विद्यमानः प्रत्ययः अस्ति। कृत्प्रत्ययः ल्युट् वा भवतु, घञ् वा भवतु, सर्वेषामपि एतेषां धातोत्तरत्वात् व्यापारार्थकत्वमिति वक्तुं शक्यते। अतः तदेव भाववाचकेन नाम भावार्थकेन इत्येवं भावः अर्थः। वस्तुतः भावो नाम शुद्धः धात्वर्थः। धात्वर्थः केवलशुद्धो भावेत्यभिधीयते इत्यनेन पुनः फलेव पर्यवस्यति, परन्तु इदानीम् अङ्गीकृत्य व्यापारः अत्र भावो नाम व्यापारः इत्यङ्गीकृत्य अयं विचारः अस्ति। गम्यर्थवान् भाववाचकेन नाम भावार्थकेन तत्काले गम्यर्थवान् ग्रामः इत्येवम् अपरः दोषः उक्तः, परन्तु पूर्वोक्तः दोषः वारयितुं शक्यते। कथम् इति चेत् गमनम् इत्यत्र ल्युट् अस्ति, तस्य व्यापारः अर्थः। यद्यपि धातोः फलमर्थः, ल्युटः व्यापारः अर्थः अस्ति इति कृत्वा धात्वर्थः फलं तत् जनकः व्यापारः ल्युट् प्रत्ययस्य अर्थः। तादृशव्यापारजन्यसंयोगाश्रयग्रामः इति प्रयोगः उपपादयितुं शक्यते। गमनाश्रयः ग्रामः इति प्रयोगः बाधितः इति मयापि वक्तुं शक्यते। कथं? धातोः फलमर्थश्चेदपि ल्युटः व्यापारः अर्थः, तर्हि फलानुकूलव्यापारः इति जातं। तदाश्रयः ग्रामस्तु नास्ति, व्यापाराश्रयस्तु चैत्रादिरस्ति इति कृत्वा अयं प्रयोगः मयापि वारयितुं शक्यते। अतः इदं कथं मन्मते दूषणं भवता वक्तुं शक्यते इति चेत् तत्र दूषणान्तरम् उक्तं। गम्यर्थवान् ग्रामः इत्येव। तत्र गमनं पाकः अत्र इदानीं व्याख्याकृद्भिः यद् दोषद्वयम् उक्तं कौस्तुभे विद्यमानं तदपि वारयितुं शक्यते। कथमिति चेत् पाको भवति इत्यस्मिन् स्थले धातोः अर्थः पाकः, घञ्यः वर्तते तत्र पाकः इत्यस्मिन् स्थले घयर्थः व्यापारः। अतः फल अनुत्पत्तिदशायामपि फलानुकूलव्यापारः भवति इति वक्तुं शक्यते। घञ् अस्ति इति कृत्वा व्यापारः इति। व्यापारविनष्टदशा व्यापारः नास्ति, फलं तु अस्ति, तदवस्थायां पाको विद्यते इति वक्तुं न शक्यते, यतोहि घञ् अस्ति, घञ् इत्यस्य व्यापारः इत्यर्थः। अतः फलानुकूलव्यापारः विद्यते इत्यंशस्तु बाधितः, अतः अयं प्रयोगः वारयितुं शक्यते। अतः सर्वत्र क्वचिदपि दोषो नास्ति, तर्हि कथम् इदं दूषणम् उपपद्यताम् इत्येवं तत्र शङ्का कृताम् अभिप्रायः। अतः अन्यद् दूषणमुच्यते गम्यर्थवान् ग्रामः इत्येवम्। गम्यर्थवान् इति गमनं पाकः इत्यादौ कृत्प्रत्ययस्य भावे विधानात् व्यापारार्थकत्वं स्वीक्रियते। अस्तु, तर्हि पूर्वोक्तः दोषः वार्यते भवतु। गम्यर्थवान् इत्यत्र इक्स्तिपौ धातुनिर्देशे इत्यनेन रोगाख्यायां णुल् बहुलम् इति सूत्रस्थवार्तिकेन धातुस्वरूपनिर्देशे इक् प्रत्ययस्य विधानात् न व्यापारार्थकत्वं सम्भवति इत्येवं। गम्यर्थवान् ग्रामः इति दूषणं पूर्वं यथा वारितं तद्वद् भवता वारयितुं न शक्यते। किमर्थम् इति चेत् गमनं पाकः इत्यत्र सर्वत्र तत्र ल्युट् वा भवतु घञ् वा भवतु सः सर्वोऽपि भावार्थे विहितः अस्ति इति कृत्वा तस्य धातोत्तरस्य तस्य प्रत्ययस्य व्यापारार्थकत्वं भवता स्वीकृत्य पूर्वोक्तः दोषः वारयितुं शक्यते। अस्तु, अङ्गीक्रियते। परन्तु गम्यर्थवान् ग्रामः इति यद् दूषणमस्ति तत्र धातोत्तर प्रत्ययस्तु अस्ति, इक् प्रत्ययः अस्ति, परन्तु सः कस्मिन् अर्थे विहितः इति चेत् इक् स्टिपौ धातुनिर्देशे इत्येवम्। इक् एवञ्च स्टिप् इत्येवं प्रत्ययद्वयम्। इक् भवति चेत् गमिः इति भवति, स्टिप् प्रत्ययः भवति चेत् गच्छतिः इत्येवं भवति। अतः
तत्र इक्ष्टिपौ इति प्रत्ययो भवतः उम्, कस्मिन् अर्थे धातोः निर्देशः कर्तव्यश्चेत् नाम धातुस्वरूपनिर्देशः कर्तव्यः अर्थः तत्र न विवक्षितः धातुः पदं बोधनीयं चेत् तत्र इक्ष्टिपौ इत्येवं भवितुमर्हति अतः इदानीं गमलधातुः मया वक्तव्यः अस्ति गमलधातुः धातुरेव मया विवक्षणीयः अस्ति अतः गच्छतिः इति मया वक्तुं शक्यते अनन्तरं गमिः इत्येवं वक्तुं शक्यते अतः सः प्रत्ययः धातुनिर्देशे न तु धात्वर्थनिर्देशे तादृशशब्दनिर्देशे एव अयं प्रत्ययः विहितः केन वार्तिकेन विहितः इदं वार्तिकं को वर्तते इति चेत् रोगाख्यायां णुल् बहुलम् इति यत् सूत्रं तादृशसूत्रव्याख्यानकाले इदं वार्तिकमस्ति अतः अनेन वार्तिकेन धातुस्वरूपनिर्देशे इक् प्रत्ययः विहितः अस्ति इति कृत्वा व्यापारार्थकत्वं न सम्भवति अतः गम्यर्थवान् ग्रामः इति तु दोषः युज्यते एव तत्र गमि इत्यनेन गमधातुः इत्येव तत्र ग्राह्यः तदर्थः नाम धात्वर्थः फलं तद्वान् ग्रामः इत्येवं युज्यते यतोहि फलाश्रयः ग्रामः इति तु युज्यते परन्तु तथा गम्यर्थवान् ग्रामः इति तु प्रयोगः लोके नास्ति अयं बाधितार्थबोधकत्वात् इदं वाक्यम् अप्रमाणमिति लोकः वदति परन्तु भवन्मते अत्र बाधः न स्यात् बाधितार्थबोधकत्वं भवता प्रदर्शयितुं न शक्यते इत्येवं तथा च गमेः गमिधातोः अर्थः संयोगः तद्वान् ग्रामः इत्यबाधितार्थबोधनात् तदापत्तिरिति भावः एवमपि एवमप्यापत्तेः इत्यस्ति मूले एवमपि नाम एवं कल्पनायामपि ल्युट् पूर्वं तावत् गमनजन्य इत्यादिषु स्थलेषु गमनाश्रयः इत्यादिषु ल्युट् अस्ति ल्युट् इत्यनेन व्यापारः बुध्यते इत्येवं यथा दोषस्य परिहारः कृतः तथा अन्यत्र भवता परिहारः क्रियते चेदपि अस्मिन् स्थले पुनः दोषः अस्ति इत्येवम् अनेन लुट् घयादेर्व्यापारार्थकत्वं नैव सम्भवति तेषां भावप्रत्ययत्वेन धात्वर्थातिरिक्त अर्थवाचित्व अयोगादिति सूचयति यत् कल्पनं कृतं तदपि न समीचीनमित्यपि अंशः अत्र द्योत्यते किमर्थं लुट् घयादेर्व्यापारार्थकत्वं नैव सम्भवति किमर्थं ते भावे विहिताः प्रत्ययाः भावो नाम धात्वर्थः एव धात्वर्थं त्यक्त्वा अन्यः कश्चन अर्थः अस्ति इति तु न धात्वर्थः एव तर्हि धात्वर्थातिरिक्त अर्थवाचित्वमेव नास्ति धात्वर्थश्च फलं तर्हि फलसम्बन्धि फलम् इत्येव भवति पाकः नाम तादृश भावे एव सः विहितः अस्ति चेत् भावो नाम धात्वर्थः धात्वर्थो नाम फलं तर्हि गमनं नाम पुनः फलमित्येव आयाति अतः पूर्वं यः दोषः उक्तः सः स्थिरः एव अस्ति भवता तथा परिहर्तुं न शक्यते शास्त्रीयरीत्या भवता परिहर्तुं न शक्यते कथञ्चित् भवता उक्तमिति स्वीकृत्य अस्माभिरग्रे गन्तव्यं तावतापि शास्त्रीयरीत्या अत्रापि भवता परिहारः वक्तुं न शक्यते इत्येवम् आपत्तेः इति ल्युट् घयन्तधातोः फलानुकूलव्यापारे शक्तिः अन्यत्र फलमात्रे इति कल्पनायाम् अपि एतद्दोषतादवस्थ्यम् इति बोध्यम् ल्युट् घयन्तधातुस्थले फलानुकूलव्यापारे शक्तिः स्वीक्रियते अन्यत्र फलमात्रे अन्यत्र नाम आख्यातादिषु स्थलेषु फलमात्रे इत्येवं कल्प्यते चेदपि एतद्दोषतादवस्थ्यमस्ति अत्र ल्युट् घयादिकं किञ्चित् नास्ति इति कृत्वा गमि इत्यस्मिन् स्थले फलमात्रं बुध्यते अतः गम्यर्थवान् ग्रामः इति प्रयोगः आपद्येत इयमपि कोटिः कौस्तुभे अस्ति ल्युट् घयन्तधातोः फलानुकूलव्यापार इत्यादिकमपि विचारः कौस्तुभस्थः एव इष्टप्रयोग अनापत्तिरपि इत्याह गम्यर्थजन्यसंयोगाश्रयः ग्रामः इत्यपि प्रयोगो न स्यात् इत्येवम् तदुत्तरकाले अपरः तत्र दोषः उक्तः अस्ति सप्तध्वंसाख्यस्य फलस्य इत्येवं तत्र अवतरणिका ननु ईक्षतेर्नाशब्दम् इत्यत्र इव अर्थपरत्वेऽपि इक्ष्टिपौ धातुनिर्देशे इति वार्तिकप्रवृत्त्या इक् प्रत्ययस्य लक्षणया व्यापारार्थकतया गमिशब्दस्य संयोगानुकूलव्यापारार्थकत्वात् न दोषः इत्यत आह स्वत्वध्वंसाख्यस्येति ईक्षतेर्नाशब्दम् इति वेदान्तसूत्रमस्ति अत्र ईक्षतेः इत्यनेन ईक्षतिः इति स्तिप् प्रत्ययः अस्ति धातुनिर्देशे विहितः स्तिप् प्रत्ययः अस्ति परन्तु तस्य प्रत्ययस्य अर्थः धात्वर्थः एव अर्थः स्वीक्रियते अस्माभिः
पाठे एतदपि दृष्टमासीत्। जनिकर्तुः प्रभृति इत्यत्र जनि इत्यत्र इक् प्रत्ययः अस्ति, परन्तु तत्र अर्थः स्वीक्रियते, धातुः न स्वीक्रियते, अपि तु धात्वर्थः स्वीक्रियते। ईक्षतेर्न शब्दम् इत्यत्रापि ईक्षतिः इत्यनेन अर्थः स्वीक्रियते। अतः इक् अर्थपरत्वेपि ईक्षतेर्नाशब्दमित्यादौ यथा अर्थपरत्वेपि वार्तिकप्रवृत्तिर्दृष्टा, तद्वत् गम्यर्थवान् ग्रामः इत्यत्रापि इक् प्रत्ययस्य लक्षणे व्यापारार्थकत्वं स्वीकृत्य संयोगानुकूलव्यापारार्थकत्वात् अस्माभिरुपपादयितुं शक्यते। अतः कश्चन दोषः एव नास्ति। अतः गम्यर्थवान् ग्रामः इति प्रयोगः मयापि वारयितुं शक्यते। गम्यर्थजन्यसंयोगाश्रयग्रामः इति प्रयोगः उपपादयितुं शक्यते एव। अतः अनुपपत्तिर्नास्ति इति यदि उच्यते, तर्हि अपरः दोषः उक्तः स्वत्वध्वंसाख्यस्य इति। यज धातोस्त्यागः अर्थः। यज धातोस्त्यागः अर्थः स च स्वीयस्वत्वध्वंसरूपः। स्वस्य यत् स्वत्वं, स्वनिष्ठं यत् स्वत्वं तद्ध्वंसरूपः यागः अस्ति इति कृत्वा स्वत्वध्वंस इत्येवम् आपत्तिः। परमते फलमेव धातोः अर्थः इत्यदि स्वीक्रियते, तर्हि स्वत्वध्वंसरूपः स्वत्वध्वंसरूपं यत् फलं तदेव त्यागः इत्येवं स्यात्। तर्हि तस्यैव ध्वंसरूपयज्यर्थस्यैव फलभावनाकरणत्वमिति। ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यादौ स्वर्गादिफलभावनायां करणत्वेन ध्वंसः एव गृहीतः भवति इत्येवम्। अतः सः स्थायीपदार्थः अस्ति ध्वंसः, अतः स्थायिनः स्थिरात्। ध्वंसस्य नाशाभावेन तत्त्वं नाम स्थायित्वमित्यभिप्रायः। स्वर्गोत्पत्त्युपपत्तौ मध्ये व्यापारस्य अपेक्षैव नास्ति, अतः कालान्तरभाविनः स्वर्गस्य उत्पत्तेः सङ्गतौ एवं सङ्गतिर्वक्तुं शक्यते। अपूर्वकल्पना अनापत्तेरिति कालान्तरभावे स्वर्गादिफलोत्पत्तिः क्षणिकाद् यागादेः कर्मणः व्यापारमन्तरेण न सम्भवतीति कृत्वा आत्मगत अपूर्वाख्यः व्यापारः कल्प्यते। तथा च अपूर्वद्वारेणैव यागादीनां फलजनकत्वमित्यपूर्वाधिकरणे सिद्धान्तितम्। यदि फलमात्रस्य धात्वर्थत्वनये निरुक्तरीत्या स्थिरात् ध्वंसादेव स्वर्गोत्पत्तिसम्भवात् तत्सिद्धान्तः भज्येत इति भावः। कालान्तरभावी स्वर्गादिफलोत्पत्तिः क्षणिकाद्यागादेः कर्मणः। कालान्तरभावी जन्मान्तरे अनुभूयमानः यः स्वर्गः सः क्षणिकः यः यागः, कर्मभूतः यः यागः तेन न भवति, व्यापारं विना न भवति इति कृत्वा आत्मगतः अपूर्वाख्यः कश्चन व्यापारः स्वीकृतः आसीत् पूर्वम्। तथा च अपूर्वद्वारेणैव यागादीनां फलजनकत्वम् इत्यपूर्वाधिकरणेऽपि तत्र सिद्धान्त्यते। परन्तु इदानीं फलमात्रं धात्वर्थः इति यदि भवता उच्यते, तर्हि फलमात्रस्य धात्वर्थत्वनये निरुक्तरीत्या स्थिरात् ध्वंसादेव, तर्हि धात्वर्थः कः? ध्वंसः। तस्यैव करणत्वमुक्तं। स च चिरस्थायी पदार्थः। तदर्थं च पुनः अन्यस्य अपेक्षा नास्ति, व्यापारादीनाम् अपेक्षा नास्ति। अतः तेनैव तत्र किं वक्तुं शक्यते? स्वर्गोत्पत्त्यादिकं वक्तुं शक्यते इति कृत्वा तत् सिद्धान्तः भज्येत। अपूर्वाधिकरणे यः सिद्धान्तः उक्तः अस्ति सः सिद्धान्तः आत्मगत अपूर्वविशेषः कश्चन अस्ति इत्येवं यः सिद्धान्तः उक्तः सः विरुध्येत एवं तत्र अभिप्रायः व्याख्याने दृष्टः अस्ति। तदुत्तरकाले तार्किकाणां मतमायाति। व्यापारमात्रं धात्वर्थः इति प्राचीनतार्किकमतं तन्निराकरणञ्च। अतः व्यापारमात्रं धात्वर्थः फलञ्च द्वितीयार्थः इत्यन्ये। तत्र फले व्यापारे पृथक् पृथक् शक्तिः इत्यादि फलव्यापारयोः धातुः इत्यदि सामान्यतः उच्यते। तर्हि तत्र गौरवं भवति। अतः प्रथमतः अतः नाम पूर्वं यस्मात् पूर्वं यः पक्षः अस्ति तत्र तस्मिन् पक्षे सर्वांशे अनुपपत्तिरासीत्, तद् यदि वारणीयं तर्हि व्यापारः धात्वर्थः इति ग्राह्यम्। तर्हि व्यापारः धात्वर्थः, फलमपि धात्वर्थः इत्युच्यते चेत् अनेकशक्तिकल्पना प्रसक्तिः। नाम फलेपि शक्तिः व्यापारेपि शक्तिः इत्येवं गौरवं भवति। तदपेक्षया फलं द्वितीयार्थः इति भवतु, व्यापारमात्रं धात्वर्थः इत्येवं। व्यापारमात्रं नाम
फलं न इत्येवम् अंशः तत्र द्योत्यते। फलं न धात्वर्थः, अपि तु व्यापारः एव धात्वर्थः इत्येवं भवतु। तदपि न। अयं पक्षोऽपि न समीचीनः। किमर्थं? व्यापारत्वेन व्यापारः धातुना बुध्यते वा, क्रियात्वेन व्यापारः धातुना बुध्यते वा इति विकल्पः। यदि व्यापारत्वेन व्यापारः धातुना बुध्यते वाच्यत्वे, व्यापारत्वेन वाच्यत्वे, व्यापारः व्यापारत्वेन धातुना बुध्यते चेत् सर्वधातूनां पर्यायतापत्तेः। यावन्तः धातवः वर्तन्ते तेषां सर्वेषामपि धातूनां व्यापारत्वेन व्यापारः वाच्यार्थः। येन रूपेण एकस्य पदस्य यत् शक्यतावच्छेदकं तदाक्रान्तः अपरस्यापि पदस्य शक्यतावच्छेदकाक्रान्तो भवति। तर्हि तयोः शब्दयोः पर्यायत्वम् इत्येवं भवति। नाम घटशब्दस्य शक्यतावच्छेदकं घटत्वं, तादृशशक्यतावच्छेदक विशिष्टः घटः कलशशब्दनिरूपितशक्यतावच्छेदकघटत्वविशिष्टः इत्येवं। नाम उभयोः पदद्वयमस्ति, शक्यतावच्छेदकं तु एकमेव। पदद्वयनिरूपित एकशक्यतावच्छेदक यदि वर्तते, नाम एकशक्यतावच्छेदकावच्छिन्न शक्तताद्वयं पदद्वयम् इत्येवं यदि अस्ति, तर्हि तयोः पदयोः पर्यायत्वम् इत्येवम् उच्यते। तर्हि एकेन धातुना व्यापारत्वेन व्यापारः बुध्यते, अपरेणापि धातुना व्यापारत्वेन व्यापारः बुध्यते चेत् तत्र पर्यायतापत्तिः। तथा सति कः श्रमः इति चेत् इदानीं सामान्यतः ईश्वरः जानाति इति वक्तुं शक्यते, परन्तु ईश्वरः चेष्टते इत्यपि प्रयोगः स्यात्। यतोहि व्यापारत्वेन व्यापारः तत्र बुध्यते एव इत्येवम्। अतः ईश्वरः जानाति, ईश्वरश्चेष्टते। वस्तुतः नैयायिकानां मते ईश्वरश्चेष्टते इत्युक्ते नेष्यते। ईश्वरस्य पुनः तत्र चेष्टा इत्यादिकं नास्ति। ईश्वरः स्वपिति यतोहि तत्र स्वापशब्दस्य यः अर्थः जानाति शब्दस्यापि स एव अर्थः अस्ति, स्वपिति इत्यस्य यः अर्थः जानाति शब्दस्यापि स एव अर्थः अस्ति इति कृत्वा तत्र ईश्वरे ज्ञानमस्ति, तर्हि जानाति इति वक्तुं शक्यते। तर्हि तत्र स्वपिति इत्यपि वक्तुं शक्यते, शयनं करोति इत्यपि वक्तुं शक्यते। अतः सर्वम् अनिष्टं तत्र आपद्येत। अन्यत्र अन्यत्रापि यत्र अनपेक्षितं तत्रापि तथा प्रयोगः स्यादित्येवम् अनिष्टमस्ति, महदनिष्टमस्ति। अतः व्यापारत्वेन व्यापारः अर्थः इति स्वीकृत्य पर्यायता अङ्गीकरणम् अत्यन्तमनिष्टसम्पादकमस्ति, अतः इदं नेष्यते। अस्तु, तर्हि क्रियात्वादिना भवतु। यतोहि ईश्वरः जानाति सत्यं, परन्तु तत्र क्रियात्वेन यदि वयं वदामः तर्हि ज्ञानादीनां तु क्रियात्वं नास्ति। अतः क्रियात्वेन व्यापारः तत्र बुध्यते। जानाति अनन्तरम् अनयोः तत्र दोषो नास्ति। स्वपिति चेष्टते इत्यादि स्थलेषु श्रमः न भवति, यतोहि क्रियात्वेन क्रिया तत्र नास्ति। अतः क्रियात्वादिना विशेषरूपेण वाच्यत्वे, विशेषरूपेण नाम क्रियात्वेन व्यापारः तत्र बुध्यते इत्यदि उच्यते। त्यजिगम्योः पर्यायतापत्तेश्च। अत्र इतोपि विचारः कर्तव्यः। द्वेधा कोटिक्रमः भवति अत्र। क्रियात्वेन सर्वेषां धातूनां क्रियात्वेन रूपेण व्यापारबोधकत्वं क्रियादिबोधकत्वम् इत्येवं यदि स्वीक्रियते, तर्हि पुनः तत्र ईश्वरः जानाति, ईश्वरः चेष्टते इत्यस्मिन् स्थले यद्यपि दोषः न भवति, सामान्यतः वारयितुं शक्यते। परन्तु तत्र अन्यथा इदानीं काचन आकुञ्चति, आकुञ्चनम् इत्यादिषु स्थलेषु सामान्यतः यद् भवति आकुञ्चनमेव परस्परं किञ्चित् विरुद्धं तत्र ग्राह्यम्। आकुञ्चनम् एवञ्च प्रसारणम् इत्येवं रीत्या एवं किञ्चित् प्रसारयति, आकुञ्चति इत्येवं किञ्चित् स्वीकृत्य तत्र सर्वत्र एतेषां पुनः किं स्यात्, परस्परं पर्यायता स्यात्। यतोहि सर्वेषां धातूनाम् इदानीं क्रियात्वेन क्रियाबोधकत्वमस्ति, अतः तयोः अपि किं स्यात्,
एतद्बोधकत्वं स्यादित्येवं। न विजातीय क्रियात्वादिनविशेषरूपेण इत्यदि उच्यते। क्रियात्वरूपसामान्यरूपेण उच्यते, तर्हि यत्र यत्र सामान्यतः क्रियाः सम्भवन्ति तत्र तेषां सर्वेषामपि धातूनां पर्यायत्वं स्यात्। क्रियाविशेषरूपेण, क्रियात्वविशेषरूपेण, क्रियात्वादिना विशेषरूपेण इति नाम क्रियात्वविशेषः, क्रियात्वव्याप्यं नाम कर्मत्वव्याप्यं यद्भवति, कर्मत्वं नाम क्रियात्वमिति, क्रियात्वव्याप्यः कश्चन धर्मः। क्रियात्वव्याप्यो धर्मो नाम इदानीं सामान्यतः इदानीं तत्र आकुञ्चनस्थले अन्यादृशी क्रिया अस्ति, प्रसारणस्थले अन्यादृशी क्रिया अस्ति। अतः तद्व्याप्यं किञ्चित् आदाय तद् यदि निरूपणं क्रियते विशेषरूपेण तथा यदि उच्यते त्यजिगम्योः पर्यायता प्रत्ययश्च इति। विशेषरूपेण वाच्यत्वे त्यजिगम्योः पर्यायता नाम त्यजि नाम ग्रामं त्यजति, ग्रामं गच्छति इति प्रयोगद्वयमस्ति। ग्रामं त्यजति, ग्रामं गच्छति, एकः एव अर्थः अस्ति। तत्र त्यजति गच्छति इत्यस्य उभयत्रापि गमनमेव अस्ति, अन्यत् किमपि नास्ति। तत्र त्यजति इत्यत्र विभागः मुख्यः अस्ति, गच्छति इत्यत्र संयोगः मुख्यः अस्ति। विभागानुकूल नाम एकः पुरुषः एकं ग्रामं त्यक्त्वा अपरं ग्रामं प्रति गच्छति इति चिन्तयामः। तत्र सः अस्मात् पूर्वतनीयात् ग्रामात् विभक्तः भवति इति यदि युष्माभिश्चिन्तनं क्रियते तर्हि ग्रामं त्यजति इति भवति इति अस्ति। अथवा अन्यस्य ग्रामस्य कृते गच्छन्नस्ति, अन्यस्य ग्रामस्य कृते नाम अन्यं ग्रामं प्रति गच्छन्नस्ति, अन्यं ग्रामं सः तथा प्राप्तुम् इच्छति इत्यभिप्रायेण यदि चिन्तनं क्रियते ग्रामं गच्छति इति भवति। तत्र क्रियाद्वयं प्रतिपादयितुं शक्यते, एका एव क्रिया अस्ति। सामान्यतः रामः अयोध्यां त्यक्त्वा वनं गच्छति इत्यस्ति स्थितिः, तत्र क्रियाद्वयं का अस्ति? सः एवं चलित्वा पद्भ्यां चलित्वा एवं वनं प्राप्नोति इत्येव स्थितिः। तर्हि अयोध्याजनाः किं चिन्तयन्ति? सः अयोध्यां त्यजति, अत्र तस्य विभागो भवति इत्ययोध्यजनाः चिन्तयन्ति। गुहः किं चिन्तयति? अस्मद्ग्रामे तस्य संयोगो भवति इति चिन्तयति। तर्हि अयोध्यां त्यजति, रामः अयोध्यां त्यजति इति अयोध्यास्थाः जनाः वदन्ति। गुहः वदति रामः अस्मद्ग्रामम् आगच्छति, गच्छति इत्येवं किञ्चित् तत्र चिन्तयति। अतः एवं रीत्या चिन्त्यमाने तत्र क्रियाद्वयं तु नास्ति एव, एका एव क्रिया वर्तते। अतः एकस्याः एव क्रियायाः सद्भावात् तत्र पुनः किं स्यात्? विशेषरूपेण युष्माभिः क्रियात्वव्याप्यविशेषरूपेण पुरस्कारेण उच्यते चेदपि किं स्यात्? त्यजिगम्योः पर्यायता प्रत्ययश्च इत्येवं। किमर्थं वस्तुतः पर्यायत्वं नेष्यते इति चेत् न, तत्र उच्यते पूर्वदेशविभागानुकूला क्रिया त्यजेरर्थः, उत्तरदेशसंयोगानुकूला सैव क्रिया गमेरर्थः इति अनयोः अर्थयोः भेदः अस्ति। तद्यदि क्रियामात्रं धात्वर्थः फलसामान्यञ्च द्वितीयार्थः इति यदि स्वीक्रियते तयोः पर्यायतापत्तिः। क्रियामात्रं धात्वर्थः चेत् अत्र क्रिया तुल्ये एव, या क्रिया विभागं जनयति सैव क्रिया फलमपि उत्तरदेशसंयोगमपि जनयत्येव। तर्हि क्रिया एका एव क्रिया विभागं प्रत्यपि कारणमस्ति, संयोगं प्रत्यपि कारणं भवति। अतः ईषद्विवक्षाभेदेन प्रयोगाः भवन्ति। तर्हि इदं फलस्य धात्वर्थकुक्षौ प्रवेशः क्रियते चेत् द्वयोः त्यजिगम्योः पर्यायता वारयितुं शक्यते। यदि क्रियात्वेन क्रिया इति स्वीक्रियते त्यजिगम्योः पर्यायत्वम् एवमप्यापद्यते इत्येवम्। तद्यदि क्रियामात्रं धात्वर्थः फलसामान्यञ्च द्वितीयार्थस्तर्हि तयोः पर्यायतापत्तिः वारयितुं न शक्यते इत्येवम्। तत्र सामान्यतः अयं पक्षः न उत्पादितः, मया साक्षात् खण्डनार्थमेव गतं। वक्तव्यं चेत् चैत्रः ग्रामं गच्छति इति उच्यते चेत् ग्रामम् इति द्वितीयार्थः फलं संयोगः, तस्मिन् संयोगे ग्रामः निष्ठत्वसमवेतत्वसम्बन्धे नान्वयति, ग्रामसमवेतसंयोगः इत्येवं जातं। द्वितीयार्थः संयोगः जनकत्वसम्बन्धेन व्यापारे अन्वयति, तादृशसंयोगजनकः व्यापारः इत्येवं तत्र भवतु एवम् अभिप्रायेण पूर्वपक्षः आसीत्। तथा उच्यते चेत् दोषः तत्र
निरूपितः एव अस्ति इत्येवम्। तत्र अयं दोषः इतोपि वारयितुं शक्यते। कथम् इति चेत् फलसामान्यं द्वितीयार्थः इति। फलसामान्यं द्वितीयार्थः इत्यत्र एषत् परिष्कारः कर्तव्यः। त्यजि धातु समभिव्याहृतद्वितीयायाः त्यजि धातु समभिव्याहृतद्वितीयायाः विभागः इत्यर्थः। गमि धातु समभिव्याहृत द्वितीयायाः संयोगः इत्यर्थः। अतः द्वयोः धातोः पर्यायत्वम् अस्ति चेदपि तत्र रामः अयोध्यां त्यजति इत्यस्मिन् अर्थे रामः अयोध्यां गच्छति इति प्रयोगः वारयितुं शक्यते। किमर्थम्? अयोध्यां त्यजति इत्यस्मिन् स्थले अयोध्यानिष्ठविभागः तत्र द्वितीयायाः अर्थः। यतोहि त्यजसमभिव्याहारे द्वितीया विभागं बोधयति इत्येवम् आयाति। तर्हि द्वितीयया विभागः बुध्यते अयोध्यां त्यजति इति वाक्ये। एतादृशप्रयोगः पर्यायतापत्तौ अयोध्यां गच्छति इत्यपि प्रयोगः स्यात् इत्येवम् आपत्तिर्दातव्या। इयम् आपत्तिः वारयितुं शक्यते। किमर्थम्? त्यजि धातुसमभिव्याहृतद्वितीयायाः विभागः अर्थः। प्रकृते गमि धातुसमभिव्याहृतद्वितीयायास्तु संयोगः अर्थः। तर्हि अयोध्यानिष्ठसंयोगः अयोध्यां गच्छति इति यदि प्रयोगः त्यजति इति वक्तव्ये गच्छति प्रयोगः स्यादित्येवं यदापादितं सः वारयितुं शक्यते। कथम् इति चेत् इदानीं तत्र त्यजि धातुसमभिव्याहृतद्वितीया नास्ति विभागस्य बोधनार्थम्। अपि तु किमस्ति? अयोध्यां गच्छति इत्येवं प्रयोगे गमि धातु समभिव्याहृतद्वितीया अस्ति। गमि धातु समभिव्याहृतद्वितीयायाः कः अर्थः इति चेत् एतत् संयोगः अर्थः। तर्हि अयोध्यानिष्ठसंयोगजनकः व्यापारः इति बाधितार्थः स्यात्। यदा सः ग्रामं त्यक्त्वा वनं गच्छति तत्काले अयोध्यां गच्छति इति प्रयोगः बाधितार्थकः भवति। किमर्थम्? अस्माभिर्द्वितीयास्थले विशेषतः परिष्कारः कर्तुं शक्यते। त्यजि समभिव्याहृतद्वितीयायाः विभागः गमि समभिव्याहृतद्वितीयायाः संयोगः इत्येवं रीत्या। अतः पर्यायधातोः पर्यायता भवति चेदपि भवद्भिः अन्यत्र आपादनं कर्तुं न शक्यते। पर्यायता इत्येतावन्मात्रं दोषो न भवति, आपत्तिपर्यन्तं गन्तव्यं, प्रयोगापत्तिपर्यन्तं गन्तव्यं। यथा पूर्वं निरूपितम्, ईश्वरः जानाति इति प्रयोगः इष्यते, ईश्वरः चेष्टते स्वपिति इति प्रयोगः नेष्यते। अतः पूर्वं सर्वधातूनां पर्यायतापत्तौ अस्माभिः प्रयोगपर्यन्तं गतमास्ति। असाधुप्रयोगः आपद्यते इत्येवं गतमासीत्। पर्यायतापत्तौ अपि किम् अग्रे किं पर्यायत्वं भवतु पर्यायत्वम् इत्युच्यते चेत् दोषः आपादनीयः अस्ति। तथा यदि अत्र उच्यते चेत् यः दोषः भवति रामः अयोध्यां त्यजति इत्यस्मिन् अर्थे रामः अयोध्यां गच्छति इति प्रयोगः स्यादिति या आपत्तिः सा सुलभतया वारयितुं शक्यते। यतोहि तत्र बाधित अर्थबोधकत्वात् गमिसमभिव्याहृतद्वितीयायाः संयोगः अर्थः संयोगानुकूल इति अयोध्यानिष्ठसंयोगानुकूल व्यापारः रामे बाधितः अस्ति इति कृत्वा बाधितार्थबोधकत्वादेव वाक्यम् अप्रमाणम्। अतः पर्यायतापत्तौ अपि श्रमः नास्ति इति यदि पूर्वतनपक्षस्य समर्थनं क्रियते चेत् तर्हि द्वितीयायाः अनेकशक्तिकल्पना प्रसक्तिरस्ति एव। किमर्थमयं पक्षः आरब्धः? व्यापारमात्रं धात्वर्थः फलं द्वितीयार्थः इति किमर्थम् आरब्धः? व्यापारे फले यदि शक्तिद्वयं कल्प्यते चेत् गौरवमस्ति इत्येतद् अनेकशक्तिकल्पने गौरवमस्ति इति कृत्वा एवम् अयं पक्षः आरब्धः। तर्हि भवताम् अत्र गौरवं नास्ति चेदपि द्वितीयास्थले तु गौरवमस्ति एव। कस्याश्चित् द्वितीयायाः संयोगः अर्थः, कस्याश्चित् द्वितीयायाः विभागः अर्थः इत्येवं भवति। फलत्वेन फलमुच्यते तर्हि पुनः पूर्वोक्तः दोषः अस्ति एव। अयोध्यां त्यजति इत्यस्मिन् अर्थे अयोध्यां गच्छति इति पदप्रयोगः स्यादेव। यदि फलविशेषः अर्थः इत्युक्त्वा सः प्रयोगः वार्यते, धातोस्तु पर्यायत्वं स्वीक्रियते, फलविशेषः द्वितीयया बुध्यते इति कृत्वा पर्यायतापत्तु यः प्रयोगे दोषः आपाद्यते सः यदि वार्यते तर्हि तत्र भवतां द्वितीयस्थले अनेकशक्तिकल्पनारूपदोषः अस्ति एव इत्येवम् उभयतः भवतां यदर्थम् अयं पक्षः आरब्धः पुनः सः दोषः भवतां पक्षे द्वितीयास्थले भवति। अतः तदपेक्षया फलं व्यापारः इत्येतदुभयं धात्वर्थः इति वक्तुं शक्यते किल इति वैयाकरणानां मतम्। अतः उभयं धात्वर्थः इत्येवं वक्तुं शक्यते इति वैयाकरणमतम् अग्रे आरप्स्यते। ततः पूर्वं
अतः पूर्वं व्याख्यानं प्राचां नैयायिकानां मतमुपक्षिपति अत इति। अतः नाम फलमात्रं धात्वर्थः इति पक्षे दोषसद्भावात् इत्यर्थः। अतः नाम पूर्वं यः पक्षः फलमात्रं धात्वर्थः इति यदि निरूप्यते तर्हि यस्मात् दोषः अस्ति तस्मात्। द्वितीयार्थः इति कर्मप्रत्ययार्थः इत्यर्थः। द्वितीय इत्युपलक्षणम्। कर्मप्रत्ययार्थः इति किमर्थं? कर्तरिलकारे द्वितीय याः कर्मणि लकारे आख्यातस्य अपि फलम् अर्थः भवति। कर्मकृतादीनां च फलमर्थः इत्येवं। कर्मकृत्स्थलेपि तथा भवति इत्येवं। कर्मकृत् नाम पक्वः, क्तप्रत्ययः पक्वः इत्यादिषु स्थलेषु क्तप्रत्ययः कर्मणि विहितः अस्ति। भोज्यम् इत्यादि ण्यत् यत् इत्यादयः प्रत्ययाः वर्तन्ते तेषां कर्म कृत् प्रत्ययाः वर्तन्ते, कर्मणि विद्यमानाः कृत् प्रत्ययाः वर्तन्ते, तेषां सर्वेषामपि फलमर्थः इत्येवं तत्र वक्तव्यं भवति इति। फलमर्थः इति अतः द्वितीय इति उपलक्षणम्। अन्ये इत्यन्ये इति अन्ये नाम प्राञ्चः नैयायिकाः एवं वदन्ति। व्यापारस्य व्यापारत्वेन धातुवाच्यत्वम् उत क्रियात्वेन रूपेण इति विकल्प्य आद्यं दूषयति। व्यापारत्वेन व्यापारः धातुना बुध्यते वा क्रियात्वेन रूपेण बुध्यते वा इति विकल्पः। प्रथमः पक्षस्त्यज्यते व्यापारत्वेन व्यापारः वाच्यश्चेत् श्रमः अस्ति इति। पर्यायतापत्तेः इत्येवम् अत्र दूषणमस्ति। पर्यायत्वं नाम तच्छक्यतावच्छेदकावच्छिन्नशक्तत्वम्। तत् इति पदेन अन्यत् किञ्चित् पदं ग्राह्यं। तच्छक्यतावच्छेदकः यः धर्मः तदवच्छिन्ननिरूपितशक्तत्वं पदान्तरे अस्ति चेत् पर्यायत्वम् इत्येवं। नाम शक्यतावच्छेदकम् एकं पदं द्वयमस्ति चेत् पर्यायत्वम् इत्यर्थः। उत्तरपक्षे धातुमात्रस्य व्यापारत्वावच्छिन्नबोधकत्वात् पर्यायत्वं। सर्वेषां धातूनां शक्यतावच्छेदकं व्यापारत्वमस्ति इति कृत्वा पर्यायत्वम् एवं दोषः आपादितः अस्ति। द्वितीयं दूषयति यदि व्यापारत्वेन रूपेण व्यापारः बुध्यते चेत् इति तत्र द्वितीयपक्षे दोषः क्रियात्वादिने इति। अत्र पक्षे ज्ञाक्री यतत्यादिधात्वर्थे क्रियात्वाभावात् तदन्तर्भावेण सर्वधातूनां पर्यायत्वं वार्यते। यद्यपि यतोहि तत्र सर्वेषां धातूनां पर्यायत्वं न भवति, केषाञ्चित् धात्वर्थानां तत्र क्रियात्वं नास्ति। यथा ज्ञा इत्यदि उच्यते ज्ञाधातोः ज्ञानवर्थः, ज्ञाने क्रियात्वं नास्ति। क्रीधातोः कृतिः अर्थः, कृतौ क्रियात्वं नाङ्गीक्रियते। यतते इत्यस्मिन् स्थलेपि तुल्यम्। इच्छति यतते, यतते इच्छति यतते, द्वेष्टि इत्यादिषु स्थलेषु धात्वर्थे क्रियात्वं नास्ति। अतः सर्वेषां धातूनां पर्यायत्वम् इति दोषो नास्ति। तथापि तद् अतिरिक्तसर्वधातूनां पर्यायतापत्रदोषः अस्ति। यत्र क्रिया भवति सरति, गच्छति, चलति इत्येवं रूपेण ये वर्तन्ते तेषां तत्र चलति गच्छति इत्यादि भवतु, तावदापि त्यजति गच्छति इत्येवं रूपेण अतः त्यजिगम्योः इति। इदञ्च ज्ञाक्री यतत्यादि भिन्नसर्वधातूनाम् अपलक्षणं त्यजिगम्योः इति उपलक्षणं। पर्यायतापत्तिम् उपपादयति पूर्वदेशे इति। पूर्वदेश विभागानुकूल इत्यादि। सैव गमेः इत्यस्ति। सैव नाम साया क्रिया, सैव क्रिया गमिधातोः एव अर्थः अस्ति। एका एव क्रिया द्वयमपि जनयति इत्येवमस्ति स्थितिः। एवं विक्लित्यादिफलानुकूलक्रिया पचादेरर्थः। अन्यत्रापि अस्माभिः चिन्तयितुं शक्यते इत्येवं। तद्यदि क्रियामात्रं धात्वर्थः तत् नाम तस्मात् एवमस्ति स्थितिः। तस्मात् यदि क्रियामात्रं धातुर्थः इत्येवं। क्रिया एका एव अस्ति इति पूर्वं निरूपितं। या क्रिया त्यजेरर्थः सैव क्रिया गमेरर्थः। यदि किञ्चित् तत्र विशेषणत्वेन न गृहीतं तर्हि भवतां श्रमः अस्ति। अतः तस्मात्, तत् नाम तस्मात्। किञ्च एतन्मते धात्वर्थान्वितप्रत्ययार्थफलाश्रयत्वं कर्मत्वं, प्रत्ययार्थफलव्यधिकरणव्यापारवाचित्वं च सकर्मकत्वम् इति वक्तव्यम्। तच्च भवति एधयतीत्यादि ण्यन्तसकर्मकेषु तत्कर्मणि च अव्याप्तम् इति बोध्यम्। परः अपि दोषः उच्यते एतन्मते।
क्रियात्वेन क्रिया इत्यादि स्वीकृत्य निरूप्यते तत्र सकर्मकत्वं किं रूपं वक्तव्यम् इति चेत् इति तत् पूर्वं निरूपितं धात्वर्थकर्मत्वं प्रथमतः कर्मत्वं धात्वर्थान्वितप्रत्ययार्थफलाश्रयत्वं धात्वर्थे अन्वीयमानः यः प्रत्ययार्थीभूतः फलरूपः अर्थः तदाश्रयत्वमेव कर्मत्वं यथा ग्रामं गच्छति इत्यस्मिन् स्थले धात्वर्थः क्रियात्वेन क्रिया तदन्वितः प्रत्ययार्थः अस्ति संयोगरूपफलविशेषः तादृश तदाश्रयत्वं कर्मत्वम् अस्य वर्तते ग्रामस्य अस्ति ग्रामं त्यजति इत्यस्मिन् स्थलेपि धात्वर्थः क्रियात्वेन क्रिया तदन्वितः प्रत्ययार्थः अस्ति द्वितीयया बुध्यमानविभागरूपः अर्थः तादृश फलाश्रयत्वं ग्रामस्य अस्ति इति कृत्वा तत्र कर्मत्वं युज्यते ग्रामस्य इत्येवं रूपेण इदानीं कर्मत्वं परिष्कारः एवं भवति प्रत्ययार्थसकर्मकत्वस्य परिष्कारः कः भवेत् धातुनिष्ठं यत् सकर्मकत्वं तत् कीदृशं रूपं स्यात् इति चेत् प्रत्ययार्थफलव्यधिकरणव्यापारवाचित्वं फलं प्रत्यार्थीभूतं यत् फलं नाम तद् ग्रामादिनिष्ठं यत् फलं तद्व्यधिकरणीभूतः यः व्यापारः तद्वाचित्वम् इत्येवं वक्तव्यं भवति सकर्मकत्वं समन्वयः गच्छति इत्यस्मिन् स्थले प्रत्ययार्थः द्वितीयायाः अर्थः फलं संयोगः तद् व्यधिकरणीभूतः संयोगः अयं ग्रामनिष्ठसंयोगः अस्ति तत् व्यधिकरणीभूतः व्यापारः चैत्रनिष्ठव्यापारः व्यधिकरणत्वञ्च तदधिकरण अवृत्तित्वं तद् अधिकरणं भवति ग्रामः तदवृत्तित्वं तु व्यापारस्य अस्ति इत्येवं रूपेण चिन्तनीयं तादृशव्यधिकरणीभूतः व्यापारः अस्य वर्तते चैत्रस्य वर्तते तद्वाचित्वम् अस्ति इति कृत्वा सकर्मकत्वम् एवं धातोः वक्तव्यमस्ति फलमादाय वक्तुं न शक्यते व्यापारवाचित्वमादाय वक्तव्यम् इदञ्च क्वचित् अव्याप्तं भवति भावयति एधयति इत्येवं भवति इति अकर्मकः भावयति इति सकर्मकः एधते इत्यकर्मकः एधयति इति सकर्मकः अस्ति इत्येवं स्थितिः अस्ति तत्र ण्यन्तसकर्मकेषु तत्तत् अव्याप्तिरस्ति ण्यन्तसकर्मकेषु धातुषु अव्याप्तिरस्ति भावयति इत्यस्ति तत्र घटं भावयति नाम उत्पादयति सम्पादयति इत्यर्थः तत्र प्रत्ययार्थः फलं पूर्वं सकर्मकत्वं किं रूपम् उक्तम् इति चेत् प्रत्ययार्थफलव्यधिकरणव्यापारवाचित्वम् इत्येवं प्रत्ययार्थः फलम् उत्पत्तिः घटं भावयति इति तादृशफलव्यधिकरण व्यापारवाचित्वं प्रथमतः कर्मत्वे पश्यामः धात्वर्थ अन्वितप्रत्ययार्थफलाश्रयत्वं धात्वर्थः भू इति नाम तत्र भावी इति तत्र निच् अस्ति निच् निजन्तधातुः इति स्वीक्रियते तदर्थः अस्ति उत्पत्त्यनुकूलव्यापारः नाम तादृश अनुकूलव्यापारानुकूलव्यापारः उत्पत्त्यनुकूलव्यापारः उत्पत्त्यनुकूलव्यापारः इति सामान्यतः घटः भवति नाम घटः उत्पद्यते इत्यर्थः घटं भावयति नाम घटम् उत्पादयति इत्यर्थः इत्येवं सम्यक् अस्ति घटम् उत्पादयति इत्यर्थः उत्पत्त्यनुकूलव्यापारः भावयतेरर्थः इत्येवमस्ति स्थितिः तत्र धात्वर्थः इत्यनेन निजर्थः यदि स्वीक्रियते अनुकूलव्यापारः प्रत्ययार्थफलम् इति नास्ति उत्पत्तिः इति कस्य अर्थः इति चेत् भूधातोरर्थः तत्र धातुद्वयमस्ति तदाश्रयत्वं तत्र घटस्य अस्ति इति कृत्वा तत्र पुनः घटस्य कर्मत्वम् उपपादयितुं न शक्यते यतोहि सः प्रत्ययार्थः नास्ति उत्पत्तिरिति तु उत्पत्तिः फलं सः भूधातोरर्थः इत्येवं सामान्यतः अकर्मकधातुस्थले फलं तत्र भवति तर्हि तत्र घटम् उत्पादयति इत्यस्मिन् घटं भावयति नाम घटम् उत्पादयति इत्यर्थः तत्र कर्मत्वं किमर्थं न भवति धात्वर्थ इति पदेन निजन्तः धातुः ग्राह्यः भावी इति धातु इत्यनेन भावी इति निजन्तः धातुः ग्राह्यः तदर्थः व्यापारः तदन्वितः
प्रत्ययार्थः इत्यनेन यद्यपि तदन्वितं फलमस्ति, किं फलम् इति चेत् उत्पत्तिरूपं फलं। कस्य अर्थः? भूधातोरर्थः। परन्तु तथा अत्र प्रत्ययार्थत्वेन तत् फलं नास्ति, धात्वर्थत्वेन तत् फलमस्ति इति कृत्वा तदाश्रयत्वमादाय घटस्य कर्मत्वं वक्तुं न शक्यते इति कर्मत्वस्य व्याप्तिः। एवञ्च वृक्षः एधते, वृक्षम् एधयति इत्येवं स्वीक्रियते चेदपि तथा वृद्ध्यनुकूलव्यापारः, तत्र वृद्धिः फलम् इत्येवं स्वीक्रियते चेत् अत्र पूर्वं यथा श्रमः उक्तः तद्वत् धातु इत्यनेन तत्र णिजन्तः धातुर्ग्राह्यः, तदर्थः अनुकूलव्यापारः, तदन्वितं फलं वृद्धिरूपं फलं वृक्षे विद्यमानं, परन्तु सः प्रत्ययार्थो नास्ति, एतद्धातोरर्थः अस्ति इत्येवम्। अतः प्रत्ययार्थभूतं यत् फलं तदाश्रयत्वं वृक्षस्य नास्ति इति कृत्वा कर्मत्वोपपादनं कर्तुं न शक्यते इत्येवं कर्मत्वलक्षणस्य व्याप्तिरस्ति अस्मिन् पक्षे इति एकं। द्वितीयं सकर्मकत्वस्यापि अव्याप्तिरस्ति इति। सकर्मकत्वं नाम प्रत्ययार्थभूतं यत् फलं तद्व्यधिकरणव्यापारवाचित्वम् इत्येवम्। इदानीम् अत्र फलं प्रत्ययार्थः एव नास्ति। कस्य अर्थः? घटं भावयति इत्यस्मिन् स्थले फलं धातोः अर्थः, भूधातोः उत्पत्तिरूपफलमर्थः। सः प्रत्ययार्थः एव नास्ति। यद्यपि फलव्यधिकरणव्यापारवाचित्वं तु अस्ति, तथापि प्रत्ययार्थीभूतं यत् फलं तद्व्यधिकरणव्यापारवाचित्वं नास्ति इति कृत्वा तत्र अनुपपत्ति नाम सकर्मकत्वस्यापि परिष्कारः, सकर्मकत्वस्यापि लक्षणं निजन्तधातोः न समन्वेतुं प्रभवति इत्येकम्। अपरम् अन्यस्मिन् तत्र एधयति इत्यस्मिन्नपि स्थले तथा वृद्धिः इति फलमस्ति। तत्र तद्व्यधिकरणव्यापारवाचित्वं तु वक्तुं शक्यते, एधयति पुरुषः, वृद्धिस्तु वृक्षे अस्ति। अतः फलव्यधिकरणव्यापारवाचित्वं तु वक्तुं शक्यते, परन्तु प्रत्ययार्थभूतं यत् फलं तद्व्यधिकरणव्यापारवाचित्वमिति वक्तुं फलं प्रत्ययस्य अर्थः एव नास्ति, तत्र धातोः अर्थः अस्ति इत्येवं तत्र अनुपपत्तिर् अस्ति एव। अतः एवं रूपेण यदि कर्मत्वस्य भवद्भिः अर्थवर्णनं क्रियते, कर्मत्वस्य परिष्कारः अन्यथा वक्तव्यः, सकर्मकत्वस्य च परिष्कारः अन्यथा वक्तव्यः, तथा सति तत्र निजन्तस्थलेषु अकर्मकधातोत्तरकाले यदि णिच् क्रियते तत्र तस्य पुनः सकर्मकत्वम् आयाति, तत्र पुनः भवताम् अनुपपत्तिरस्ति एव इत्येवं रूपेण तत्र अव्याप्तिरप्यस्ति इति दूषणं दत्तं। तदुत्तरकाले वैयाकरणानां मतमायाति फलव्यापारो धात्वर्थः इत्येवं। तं पक्षम् अग्रिमकक्षायां पश्यामः। नमस्कारः।